द्वितीयवर्षस्य तत् द्वितीयवर्षस्य अस्ति इदानीं तदेव निष्ठवान् तद् स्टाफ् रूम् मध्ये एव नासीत् पुस्तकं तृतीयवर्षस्य वर्गं गतमेतत् मया चित्वा कल्पितमासीत् एवं सः अन्यः तत् स्वीकृत्य गतवान् पुस्तकं किन्तु तस्मिन् स्थाने अन्यत् पुस्तकं महाराजेन स्थापितं तत् स्वीकृत्य अहम् आगतवान् सरिति सर्वे सन्ति एवमासीत् तत्र ननु तर्हि प्रबन्धान्तर्वर्तिनां केषाञ्चित् नीरसानां पद्यानां काव्यत्वं न स्यादिति चेत् महाग्रन्थस्य मध्ये वर्तमानानां रसरहितानां पद्यानां काव्यत्वं न भवेत्। रसवन्तौ शब्दार्थौ काव्यमिति स्वीक्रियते चेत् नीरसयोः शब्दार्थयोः काव्यत्वं न भवति। तदा महाकवीनां महाकाव्येषु रसहीनाः ये श्लोकाः भवन्ति तेषां काव्यत्वं न सिद्ध्यति इति आक्षेपः। महाकाव्यस्य अन्तः वर्तमानानां केषाञ्चित् नीरसानां पद्यानां काव्यत्वं न स्यादिति चेत् न रसवत्पद्यान्तर्गत नीरसपदानामिव पद्यरसेन प्रबन्धरसेन एव तेषां रसवत्ताङ्गीकारात् काचित् युक्तिः प्रदर्शिता एव समीचीना अस्ति वा न वा काचित् युक्तिस्तु अस्ति। कश्चन श्लोकः भवति रसवान् श्लोकः भवति चत्वारः चरणाः भवन्ति पदानि भवन्ति। तस्मिन् श्लोके ये ये शब्दाः प्रयुक्ताः सन्ति तेषु सर्वेषु शब्देषु रसः न भवति। सर्वेषु शब्देषु न भवति। श्लोके केषुचित् शब्देषु भवति रसः। अथापि अस्माभिः किमुच्यते अयं श्लोकः रसवान् इति उच्यते। सरसपद्ये अपि केषुचित् शब्देषु तिष्ठति रसः, सर्वेषु शब्देषु न तिष्ठति रसः। तदा किं भवति अस्माभिः उच्यते इत्थं व्यवहारः क्रियते अयं श्लोकः सरसः रसवान् श्लोकः इति व्यवहारः क्रियते। तत्र
केषुचित् श्लोके शब्देषु रसः दृश्यते। एवं केषुचित् शब्देषु रसः दृश्यते, अन्ये शब्दाः निरसाः सन्ति। अथापि पूर्णस्य श्लोकस्य सरसः अयं श्लोकः इति व्यवहारः भवति यथा, तथा एव कस्मिंश्चित् ग्रन्थे एकः सर्गः अस्ति इति वयं स्वीकुर्मः। सर्गे 50 श्लोकाः सन्ति। तत्र अयं सरसः, अयं सरसः, अयं सरसः इति सरसः। मध्ये मध्ये केचन नीरसाः श्लोकाः, रसः तत्र नास्ति। किन्तु रसवत् पद्यानि यानि सन्ति, रसयुक्तानि पद्यानि यानि सन्ति, तेषां मध्ये वर्तमानानां नीरसानां पद्यानामपि सरसत्वम् अङ्गीकरणीयमेव भवति। समानन्यायः। यतोहि समग्रवाक्यस्य निर्माणार्थं श्लोके, समग्रवाक्यं खलु श्लोकः, समग्रवाक्यस्य निर्माणार्थं सरसशब्दानां यथा कार्यमस्ति तथा नीरसशब्दानामपि कार्यं भवति। एवं महाकाव्ये अपि नीरसश्लोकाः ये वर्तन्ते तेपि कथानिरूपणार्थं महत् कार्यं कुर्वन्ति। तथा भवति खलु, कथानिरूपणार्थं तादृशश्लोकाः आवश्यकाः एव। तदा मध्ये मध्ये सरसाः श्लोकाः कर्तुं शक्याः भवन्ति। कथानिर्वाहः सम्यक् स्यात् पूर्वं, ततः परं रसः भवति। तस्मात् तत्र वर्तमानाः सर्वे श्लोकाः सरसाः वर्तन्ते इति नास्ति। नीरसाः श्लोकाः वर्तन्ते महाकाव्ये, अथापि प्रबन्धस्य कश्चन रसः इति भवति। कश्चन प्रबन्धः महाकाव्यम् इति स्वीकुर्मः। उदाहरणं रामायणं। रामायणमहाकाव्यं वयं स्वीकुर्मः। तत्र प्रबन्धरसः, समग्रग्रन्थस्य कश्चन रसः, समग्रस्य ग्रन्थस्य कश्चन रसः, करुणरसः अस्य काव्यस्य। करुणः प्रबन्धरसः अस्ति महाभारते। रामायणे, महाभारते शान्तरसः, कुमारसम्भवे शृङ्गाररसः, शिशुपालवधे वीररसः, अभिज्ञानशाकुन्तले शृङ्गाररसः, प्रबन्धरसः, समग्रग्रन्थस्य तात्पर्यरूपेण दृश्यमानः रसः। तात् समग्रं ग्रन्थं भवान् स्वीकृत्य दृढम् एवं मर्दनं करोति चेत् सारवान् बिन्दुः कश्चन पतति, सा रसः। एवं महाभारतग्रन्थं स्वीकृत्य एवं मर्दनं क्रियते चेत् एकः बिन्दुः पतति, एवं शान्तरसः। प्रबन्धरसः किमस्ति? वीररसः। पठनेनैव स्वयं ज्ञायते। नैषधकाव्ये शृङ्गाररसः, रघुवंशे शान्तरसः, पठनेनैव ज्ञायते। प्रबन्धस्य रसः यः तिष्ठति तद् रसप्रतिपादनसोपानत्वेन नीरसाः श्लोकाः अपि सम्भवन्ति। प्रधानभागं प्रतिपादयति, अन्येषां श्लोकानामपि योगदानं वर्तते एव। तस्मात् सरसपद्यानां मध्ये ये रसहीनानि पद्यानि भवन्ति तेषामपि सरसत्वम् अङ्गीकर्तव्यं भवति। हेल्पर् भवति खलु सः अपि श्लोकः। तस्मात् एतत् सरसपद्यसम्पर्कात् नीरसश्लोकानामपि सरसत्वम् अङ्गीक्रियते।
यथा अत्र सरसशब्दानां सम्पर्कात् नीरसशब्दानामपि सरसत्वम् अङ्गीकृत्य अयं श्लोकः रसवान् सरसः श्लोकः इति व्यवहारः। तदेव वदति। रसवत्पद्यान्तर्गत नीरसपदानां पद्यरसेन यथा रसवत्ता अंगीक्रियते रसवत्पद्यान्तर्गत नीरसशब्दाः यथा अत्र सन्ति नीरसशब्दाः तेषां पद्यरसेन पद्ये कश्चन रसः भवति पद्यरसः केवलं पर्टिक्युलर् अस्मिन् श्लोके स्थितः रसः पद्यरसः एभिः शब्दैः अयम् अभिव्यज्यते। एतेन एतेषामपि रसवत्ता अङ्गीक्रियते। रसः अस्ति इति कारणं यतोहि अत्र एते शब्दाः एनम् अभिव्यञ्जयन्ति केवलम् एते एव नाभिव्यञ्जयन्ति येषां हेल्प् अस्ति हेल्प् विना न भवति। तस्मात् एतेषां शब्दानां सम्पर्कात् येषामपि सरसत्वम् अङ्गीक्रियते। तद्वत् नीरसश्लोकाः महाकाव्येषु सन्ति चेदपि सरसश्लोकाः यत् रसाभिव्यञ्जनरूपं कार्यं कुर्वन्ति तत्र येषामपि हेल्पिङ्ग् तिष्ठति एव। तदेव सः उक्तः रसवत्पद्यान्तर्गत नीरसपदानामिव पद्यरसेन प्रबन्धरसेन एव तेषां नाम नीरसानां श्लोकानां महाकाव्ये रसवत्ता अङ्गीकारात् यत्तु नीरसेष्वपि गुणाभिव्यञ्जक वर्णसद्भावात् दोषाभावात् अलङ्कारसद्भावात् च काव्यव्यवहारः सः रसादिमत् काव्यबन्धसाम्यात् गौण एव। बहु स्पष्टम् उक्तवान्। इदानीं प्रश्नः भवति तर्हि मुक्तकानि इति कानिचन मुक्तकानि नाम यत् पद्यं तत् सपरेट् मुक्तकं तत् महाकाव्ये सर्वोऽपि श्लोकः अन्येन श्लोकेन सम्बद्धः गच्छति खलु अन्यश्लोकसम्बद्धः श्लोकः सपरेट् न भवति। नव्यकाव्यकर्तारः कुर्वन्ति खलु सपरेट् पद्यं मेघः वर्ण्यते वायुः चलति मेघः गच्छति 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 एकं काव्यं समाप्तं। इदानीं पुष्प टापिक् पुष्पं प्रातः विकसति गन्धं ददाति सुन्दरं दृश्यते द्वितीयं काव्यं समाप्तम्। इदानीं शिला एवं पृथक् मुक्तकश्लोकाः इति यथेच्छं लभ्यन्ते। मुक्तकश्लोकाः यथा अस्माभिः स्वीकर्तुं शक्यन्ते सुभाषितश्लोकाः मुक्तकश्लोकाः। भर्तृहरेः नीतिशतकं स्वीकुर्मः चेत् तत्र कथा नास्ति। प्रतिश्लोकं वयं भिन्नं अर्थं पश्यामः। सर्वोऽपि श्लोकः स्वीयं भिन्नमर्थं प्रतिपादयति अन्येन श्लोकेन न सम्बद्धः। कथा अस्ति चेत् अन्यश्लोकेन सम्बद्धः भवति श्लोकः। तस्मात् मुक्तकम् इत्युच्यते। मुक्तकम् मुक्तकेषु रसः प्रायः न भवति। मुक्तकेषु नीतिः सूच्यते। काचित् नीतिः उच्यते विद्या नाम
नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं विद्या भोगकरी यशश्चुककरी विद्या गुरूणां गुरुः विद्या बंधुजनो विदेशगमने विद्या परा देवता विद्या राजसु पूज्यते नहि धनं विद्या विहीनः पशुः। सुभाषितम्। केयूराणि न भूषयन्ति पुरुषं हारान चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते किल भूषणानि सततं वाग्भूषणं भूषणम् अखिल भूषणानि क्षीयन्ते वाग्भूषणं यदस्ति तदेव भूषणम्। ईदृशाः श्लोकाः पृथक् पृथगर्थं प्रतिपादयति। भगवद्गीता यां मुक्तकाः अपि लभ्यन्ते, किन्तु विषयः कश्चन एकः निरूप्यमानः तत्र तिष्ठति, तदा अन्यसम्बन्धः भवति, वैषयिकसम्बन्धः उत्पद्यते। सुभाषितग्रन्थेषु तथा न भवति, भिन्नं किमभवत्, वैषयिकसम्बन्धः एव न तिष्ठति। भगवद्गीतायां मुक्तकः अपि लभ्यते। तत्र रसः न भवति। विभाव अनुभावादीनां संयोगे सति रसः, विभावादीनां वर्णनं न भवति चेत् न रसः। तर्हि तत् काव्यं वा न वा इति प्रश्नः भवति। तत् काव्यमिति व्यवहारः सामान्यैः अत्र क्रियते जनैः। सरसौ शब्दार्थो एव काव्यमिति लक्षणं स्वीक्रियते चेत् तादृशेषु मुक्तकात्मकेषु श्लोकेषु काव्यत्वं न भवति खलु इति शङ्का। तदा सः उक्तवान् युष्माभिः सम्यक् शङ्कितं तत् काव्यं न भवति, भवतां पक्षे एव अहमप्यस्मि इति उक्तवान्, तत् काव्यं न भवति। तर्हि काव्यं काव्यमित्युच्यते तत् गौणव्यवहारः, गौणव्यवहारः। तदेव सः उक्तवान् यत्तु नीरसेषु अपि रसहीनेषु श्लोकेषु अपि गुणाभिव्यञ्जकवर्णसद्भावात् गुणाभिव्यञ्जकवर्णानाम् अस्तित्वकारणात् गुणाभिव्यञ्जनानुकूलवर्णाः तत्र सन्ति। रसः अस्ति चेत् गुणाः अभिव्यज्यन्ते वस्तुतः, रसः नास्ति तादृशवर्णस्तु अस्ति तावदेव, रसः नास्ति। तस्मात् गुणाभिव्यञ्जकवर्णाः तूष्णीं तिष्ठन्ति, प्रयुक्ताः सन्ति। वर्णाः सन्ति इति तादृशवर्णाः सन्ति इति कारणात् पुनः तथा दोषः अपि महान् नास्ति इति दोषाभावात्, दोषः अपि महान् नास्ति इति कारणात् अलङ्कारसद्भावात् यत्किञ्चित् अलङ्कारः अस्ति इति कारणात् अलङ्कारः वर्तते श्लोके। सुभाषितश्लोक एव अलङ्कारः कोऽपि तिष्ठति तत्र, रूपकम् उपमा उत्प्रेक्षा अलङ्काराः सम्भवन्ति। तस्मात् अलङ्कारसद्भावाच्च काव्यव्यवहारः यः क्रियते सः रसादिमत् काव्यबन्धसाम्यात् गौण एव। रसादियुक्त काव्यबन्धः, बन्धः नाम रचना विन्यासः, बन्धः विन्यासः। रसयुक्त काव्यबन्धः काव्यविन्यासः यः अस्ति तत् सादृश्यात् काव्यं काव्यमिति गौणव्यवहारः भवति, तत् साम्यं दृश्यते। रसः नास्ति चेदपि अलङ्कारः अस्ति,
माधुर्यादिगुणाव्यञ्जकवर्णाः सन्ति, दोषः अपि महान् न दृश्यते, पुनः छन्दसापि कृतमस्ति पद्यवत्। तर्हि काव्यम् इति व्यवहारः। यथा अत्र स्वामीनाम् अत्र स्टेच्यू अस्ति, तं दृष्ट्वा स्वामिनः सन्ति, अत्र प्रणामः क्रियते। स्वामिनः सन्ति तत्र, स्वामिनः सन्ति वा? भवतां मते किं? स्टेच्यू तत्र स्वामिनः सन्ति वा? स्वामिनां विग्रहः भवति। गौणव्यवहारः स्वामी, मुख्यव्यवहारः न भवति। तद्वत् तत्समानतया दृश्यते खलु, व्यवहारः भवति। तस्मात् मुक्तकेषु रसः अस्ति चेत् काव्यमेव, रसः नास्ति चेत् तर्हि किं ब्रूमः? अयं रसवत् पद्यसाम्यात् काव्यम् इति गौणव्यवहारं कुर्मः, मुख्यव्यवहारः न भवति। अर्थात् वस्तुतः तत् काव्यं न इत्यभिप्रायः। रसहीनः अपि च सपरेट् मुक्तः कश्चन श्लोकः वा तर्हि सः काव्यं न भवति। महाकाव्ये तथा न भवति। सरसश्लोकाः ये सन्ति मध्ये मध्ये, तैः साकं सम्बद्ध एव अयं श्लोकः, नीरसः श्लोकः अन्यश्लोकसम्बद्धः भवति, तस्य हेल्पर् भवति अयम्। तस्मात् तस्य काव्यत्वं स्वीक्रियते। अत्र तु मुक्तः भवति इति कारणात् सः पतितः भवति श्लोकः, उद्धर्ता कोऽपि नास्ति तस्य। तर्हि काव्यलक्षणं प्राचीनाः सम्यक् उक्तवन्तः स्युः। काव्यप्रकाशकारादयः काव्यलक्षणप्रस्तावे पतिताः, किन्तु प्राचीनाः सम्यक् उक्तवन्तः स्युः इति चेत् प्राचीनग्रन्थाः अपि मया दृष्टा इति कथयति दर्पणकारः। प्राचीनाः सर्वे श्रेष्ठाः इति मा गृह्णाति। यत्तु वामनेन उक्तं, वामनाचार्याः कश्मीरदेशे प्रसिद्धाः, एते वैयाकरणाः। काशिका ग्रन्थः यः अस्ति, द्वाभ्यां विरचितः ग्रन्थः इत्युच्यते। तत्र वामनः काव्यालङ्कारसूत्रवृत्तिः इति ग्रन्थं कृतवान्। वामनेन उक्तं रीतिरात्मा काव्यस्य इति। काव्यस्य आत्मा रीति, रीतेः लक्षणमुक्तवान् पदसङ्घटना रीति। पदसङ्घटना नाम पदसंयोजनं, पदसंयोजनं रीतिः भवति। रीतिः काव्यस्य आत्मा, अर्थात् देहावयवानां संयोजनं देहस्य आत्मा भवति वा? देहावयवानां संयोजनं पादयोः, हस्तयोः, कर्णयोः, नासायाः एवं संयोजनम् आत्मा तन्न भवति। पश्यतु, प्राचीनाः सम्यक् उक्तवन्तः इति मा गृह्णाति। प्रायः सर्वे किं कुर्वन्ति, प्राचीनग्रन्थे चेत् सम्यक् स्यात् इति वदन्ति, तथा मा गृह्णाति। पुराणमित्येव न साधु सर्वं। कालिदासेन उक्तं मालविकाग्निमित्रे, पुराणमित्येव न साधु सर्वम्। यत् ओल्ड् इति कारणात् साधु इति न मन्तव्यम्। गौतमादयः न्यायशास्त्रम् अत्यन्तं पूर्वकाले एव कृतवन्तः। तदुत्तरकाले शङ्कराचार्यः तत् शास्त्रं खण्डितवान्। एतत् न भवति, एवं वक्तुं न शक्यम्। पतञ्जलिः बहु पूर्वकाले एव योगसूत्राणि विरचितवान्। तदुत्तरकाले शङ्कराचार्यः तत् खण्डितवान्। एतत् न भवति, भवद्भिः यदुक्तं।
सिद्धान्ते यदुक्तं तन्न भवति यतो हि योगशास्त्रेपि द्वैतमेव उच्यते। पूर्विकैः उक्तं सर्वं साधु समीचीनम् इति न मन्तव्यम्। स तु वामनाचार्यः कश्मीरदेशे बहु प्रसिद्धः। पूर्वकाले तथैव आसीत्। शारदापीठं नाम कश्मीरदेशः आसीत्। शारदापीठम् इत्युच्यते। पुनः व्यासपीठम् इत्यपि अस्ति तत्रैव। व्यासः अपि तत्रैव वर्तते, सरस्वती अपि तत्रैव तिष्ठति। शारदापीठम् इति अत्र अस्ति, तत्र शारदापीठम्। इदानीं तथा जातम्। दोषाः ते तान् कश्मीरपण्डिताः इति सन्ति खलु अद्य। देशं त्यक्त्वा आगताः, भारते अन्यत्र गताः। अध्ययनं नास्ति, सम्प्रदायः विच्छिन्नः, विद्या नष्टा जाता। तद् अस्माकं शास्त्रग्रन्थेषु वयं पश्यामः यत् तत्र प्रायः बहवः पण्डिताः कश्मीरीयाः। पाणिनिः अपि कश्मीरात् ततः परप्रदेशे पाकिस्तान् प्रदेशीयः आसीत्। पतञ्जलिः अपि कश्मीरदेशे। कश्मीर्याः एव सर्वे। वामनः, जयादित्यः, पुनः कैयटः, व्याकरणसम्प्रदाये बहु प्रसिद्धः कैयटः। साहित्यशास्त्रे भामः, दण्डी न भवति, दण्डी तमिळ्नाडुप्रदेशीय। रुद्रटः, वामनः, उद्भटः, ऊवटः, आनन्दवर्धनः, राजशेखरः महाराष्ट्रीय, क्षेमेन्द्रः, कुन्तकः, अभिनवगुप्तः, काव्यप्रकाशकारः, मम्मटः। किं पूर्वभारतस्य न्यायशास्त्रे केचन प्रसिद्धाः। गदाधरभट्टः, गङ्गेशोपाध्यायः, अलङ्कारशास्त्रे अस्ति रूपगोस्वामी, मधुसूदनसरस्वती सर्वशास्त्रपण्डितः, पूर्वदेशीयः वङ्गीयः मधुसूदनसरस्वती। अद्वैतदर्शने बहु प्रसिद्धः अस्ति। एवं केचन सन्ति। उत्कलदेशीयः तदुक्तम्। उत्कलदेशीयः एवं सन्ति केचन। अप्पयदीक्षितः तमिळ्नाडुप्रदेशीयः, जगन्नाथः आन्ध्रप्रदेशीयः। केचन काशीपण्डिताः सन्ति, काश्यां स्थिताः। नागेशभट्टः महाराष्ट्रीयः किन्तु काश्याम् आसीत्। जयन्तभट्टः कश्मीरीयः काश्याम् आसीत्, नैयायिकः। विश्वनाथपञ्चाननः काश्याम् आसीत्। मुक्तावलीग्रन्थः अस्ति। किन्तु पर्सेण्टेज् मध्ये वयं तत् परिशीलयामश्चेत् कश्मीरीया आल्मोस्ट् कश्मीरीया।
साहित्यशास्त्रेषु 90% कश्मीरदेशानामेव प्रभावः तेषामेव तथा आसीत्। क्षेमेन्द्रः, कुन्तकः, हेमचन्द्रः गुजरात्, कः माघः गुजरात्, गुजरात् प्रदेशे। कश्मीरदेशीयाः महाकवयः न सन्ति। भारविः कर्णाटकदेशे आसीत्, माघः गुर्जरदेशीयः, कालिदासः मध्यप्रदेश महाराष्ट्रप्रदेशीयः, श्रीहर्षः कनौज उत्तर प्रदेश। किंतु बहवः काव्यकाराः उत्पन्नाः कश्मीरदेशे, बहवः कवयः। वामनः अपि कश्मीरीयः। रीतिरात्मा काव्यस्य इति तन्न भवति रीतेः संघटना विशेषत्वात्। संयोजन विशेषः अंशः रीतिः इत्युच्यते। पदानां संयोजनं विशिष्टा पदरचना रीतिः इति वामनस्य एव सूत्रं। विशिष्टा पदरचना रीतिः। पदरचना काव्यस्य आत्मा भवितुं नार्हति। दर्पणकारः उक्तवान् संघटनायाश्च अवयव संस्थानरूपत्वात् आत्मनश्च तद्भिन्नत्वात्। संघटना नाम संयोजनं। संघटना इति शब्दः युच् प्रत्ययान्तः, तस्मात् स्त्रीलिङ्गे प्रयुक्तः। युच् प्रत्ययान्तः शब्दः स्त्रीलिङ्गे भवेयुः इति नियमः अस्ति पाणिनीयसूत्रं। युजन्तः स्त्रियाम् इत्येव सूत्रम्। तस्मात् संघटना संयोजना इत्यपि वक्तुं शक्यते। निच् प्रत्ययान्तधातूनां युच् प्रत्ययः कर्तुं शक्यते। निच् प्रत्ययान्तानां शुद्धधातूनां निच् प्रत्ययः न भवति, केवलं त्रयाणां सम्भवति, न द्वयोः सम्भवति। आसधातोः श्रन्थधातोः। उपासते जनाः भगवन्तम् उपासते, उपासना इति वक्तुं शक्यते। गच्छति गमनम् इति भवति, गमना इति न भवति। गमयति गमना भवितुमर्हति। निजन्तधातूनाम् आसधातूनां श्रन्थधातोश्च। आसधातो श्रन्थधातोश्च न्यासश्रन्थो युच् इति सूत्रं। संघटना इति श्रूयते। प्रतिपादना इत्यादि शब्दाः तथैव। रचना, रचनम् इत्यपि वक्तुं शक्यम्। अर्थः समानः, प्रत्ययः भिन्नः भवति। रचनम् इति चेत् ल्युट् प्रत्ययः, रचना इति चेत् युच् प्रत्ययः। युच् ल्युट् समानम्। रीतेः संघटना विशेषत्वात् संघटनायाश्च अवयवरूपत्वात्। संघटनाया अस्ति, संघटना काव्यशरीरे अंगरूपेण तिष्ठति, अवयवरूपेण तिष्ठति, बहिरवयवरूपेण तिष्ठति। तस्मात् कारणात् पुनः आत्मनश्च तद्भिन्नत्वात्। आत्मा यः अस्ति सः तद्भिन्नः। तद्भिन्नः नाम अवयवभिन्नः आत्मा। पुनः कश्मीरपण्डितेषु अग्रगण्यः अस्ति अत्र आनन्दवर्धनः। तेनापि सम्यक् लक्षणं न उक्तं। पश्यतु दर्पणकारः कथम् अध्ययनं, कीदृशम् अध्ययनं कृतवान्।
यच्च ध्वनिकारेण उक्तम् ध्वनिकारेण उक्तम् अर्थः सहृदयश्लाघ्यः काव्यात्मायो व्यवस्थितः वाच्य प्रतीयमानाख्यौ तस्य भेदौ उभौ स्मृतौ। वामनाचार्य खंडितः वामनानुयायिन सर्वे सभात्यागं कृतवन्तः। अस्माकं मानभङ्गः अत्र दृष्टः, वयं गच्छामः। तो हि एकेन वाक्येन खण्डितः। महता प्रयासेन ग्रन्थं कृतवान् वामनाचार्यः तस्मिन् काले, इदानीम् एषः नाशितः। ध्वनिकारेण पुनः यदुक्तमस्ति अर्थः सहृदयश्लाघ्यः काव्यात्मायो व्यवस्थितः वाच्य प्रतीयमानाख्यौ तस्य भेदा उभौ स्मृतौ। ध्वन्यालोकग्रन्थस्य एषा द्वितीया कारिका भवति। प्रथमकारिकायाम् उक्तवान् काव्यस्य आत्मा ध्वनिरिति बुधैर्यस्समां नादपूर्वः तस्याभावं जगदुरपरे भाक्तमाहुस्तमन्ये इत्यादि कारिकाम् उक्तवान्। काव्यस्य आत्मा ध्वनिर्भवति। ध्वनिः लाक्षणिकः इति केचन उक्तवन्तः। ध्वन्यर्थः लाक्षणिकः, लक्ष्यार्थः इति केचन उक्तवन्तः। भाक्तमाहुस्तमन्ये ध्वनिः नास्ति एव इति केचन उक्तवन्तः। केचन लक्ष्यार्थः इत्युक्तवन्तः। अन्ये केचन ध्वनिः इति कश्चन पृथगर्थः अस्ति, अयं वाच्यः अपि न भवति नापि लक्ष्यार्थः, अयं भिन्न एव कोऽपि अर्थः अस्ति, किन्तु तस्य स्वरूपं वक्तुं न शक्यम्। एतदित्थमस्ति इति वक्तुं न शक्यम् इति केचन उक्तवन्तः। एवं विप्रतिपत्तयः सन्ति इति कारणात् ध्वनेः लक्षणं मया उच्यते इति प्रथमश्लोके सः प्रतिज्ञां करोति आनन्दवर्धनः। द्वितीयश्लोके वदति अर्थस्य हृदयश्लाघ्यः काव्यात्मायो व्यवस्थितः वाच्य प्रतीयमानाख्यौ तस्य भेदा उभौ स्मृतौ। अत्र किं जातं? काव्यात्मा ध्वनिः व्यङ्ग्यार्थः इति स्वीकुर्मः। अत्र व्यङ्ग्यार्थः सहृदयश्लाघ्यः। अयं सहृदयश्लाघ्यः काव्यात्मा इति व्यवस्थितः। काव्यात्मा इति एषः निर्णीतः अस्ति, परिकल्पितः अस्ति अस्माभिः। अयं व्यङ्ग्यार्थः यः अस्ति तस्य द्वौ भेदौ। अयं व्यङ्ग्यार्थः कीदृशः अस्ति? वाच्यः इति कश्चन अर्थः अस्ति, मुख्यार्थः, लक्ष्यार्थः। आभ्यां द्वाभ्यामपि अर्थाभ्याम् अत्यन्तं पृथग्भूतः अर्थः व्यङ्ग्यार्थः इति निर्णयः अस्ति। इदानीं परिशीलयामः। व्यङ्ग्यार्थः यः अस्ति तस्य वाच्यप्रतीयमानाख्यौ तस्य भेदौ उभौ स्मृतौ इति कारिकायां ध्वनिकारः उक्तवान्। वाच्यः प्रतीयमानः इति द्वौ भेदौ। त्रयः अर्थः वाच्यः, लक्ष्यः, व्यङ्ग्यः। अत्र व्यङ्ग्यार्थः ध्वनिः इत्युच्यते। एष एव वस्तुतः काव्यात्मा इत्युच्यते। अयमेव वस्तुतः सहृदयश्लाघ्यः। काव्यप्रियाणाम् अत्यन्तं श्लाघ्यः अर्थः अयमेव। अस्य द्वौ भेदौ, द्वौ प्रकारौ। प्रथमः प्रकारः वाच्यः, द्वितीयः प्रकारः प्रतीयमानः। सम्यक् उक्तमस्ति वा? भवतां दृष्ट्या किं सम्यक् अस्ति वा? आनन्दवर्धनाचार्यैरुक्तम् अलङ्कारशास्त्रविभु
व्यवस्थापकत्वादिति जगन्नाथपण्डितः अपि प्रशंसति। अलङ्कारशास्त्रव्यवस्थापकत्वात् इति स्वग्रन्थे प्रशंसति। अलङ्कारशास्त्रव्यवस्थामेव कृतवान्, सा एव व्यवस्था सम्प्रति चलति। भवद्भिः किमुच्यते? सम्यक् उक्तमस्ति खलु। आनन्दवर्धनाचार्यैरुक्तं केचन कश्मीरदेशे ध्वनिकार इति शब्दग्रहणेनैव उत्तिष्ठति, शेर् त्यजन्ति। आनन्दवर्धन इति प्रतिदाभिधानः प्रसिद्धश्लोकः अस्ति। आनन्दवर्धन इति प्रथिताभिधानः। तत्त्वालोकः इति कश्चन अद्वैतशास्त्रीयग्रन्थः आसीत्, तस्य सः न लभ्यते अद्य। महान् जनः दर्पणकारः उक्तवान्, भवतां शौर्यं भवतां देशे, विद्वान् सर्वत्र पूज्यते, अविद्वान् न पूज्यते। आनन्दवर्धनाचार्यस्य पाण्डित्यम् अस्माकं पुरस्तात् न भवति। व्यङ्ग्यार्थः कः इति उक्तं भवता, वाच्यार्थात् भिन्नः इत्युक्तम्। एवं व्यङ्ग्यस्य पृथक्त्वे सति वाच्यः व्यङ्ग्यस्य कथं प्रकारः सम्भवति वा? प्रकारः पश्यामः। आम्रवृक्षः, कदलीवृक्षः, यः कोऽपि चन्दनवृक्षः भवति। चन्दनवृक्षः आभ्यां भिन्नः इति उक्तं, यतोहि अत्र फलं न भवति। चन्दनवृक्षस्य भेदद्वयं, कश्चन आम्रः, कश्चन अन्यः यः कोऽपि श्रीगन्धः इति भेदः। अरे आम्रवृक्षात् अयं पृथग्भूतः वृक्षः इति पूर्वमुक्त्वा इदानीं चन्दनवृक्षस्य आम्रवृक्षः प्रकारः कथं सम्भवति? न सम्भवति एतत्। अस्माभिः इत्थमुक्तं जगति मनुष्याः, पशवः, पक्षिणः इत्युक्तम्। एते सर्वे भिन्नजातीयाः, मनुष्याः, पशवः, पक्षिणः इत्युक्तम्। इदानीं मनुष्याणां प्रकाराः उच्यन्ते अस्माभिः। पुरुषः, स्त्री, गरुडः। कुतः आगतः गरुडः? अरे पक्षिणां मध्ये गणितः गरुडः अत्र आगतः। ईदृशं पाण्डित्यं कलिङ्गदेशे भवान् मा प्रदर्शयतु, भवतां पर्वतप्रदेशे प्रदर्शयतु। तो कारिकाया अर्थः तथैव फलति। अर्थस्य हृदयश्लाघ्यः, काव्यात्मा योग्यवस्थितः, वाच्च प्रदीयमानाख्यौ तस्य भेदावुभौ स्मृतौ। स्पष्टमस्ति खलु। काव्यात्मत्वेन प्रसिद्धः यः ध्वनिः अस्ति तस्य वाच्यः प्रतीयमानः इति वाच्य प्रतीयनामकौ द्वौ प्रकारौ। द्वितीयकारिकायामेव एषः क्लीन् बोल्ड् जातः अस्ति। कथमग्रे क्रीडति? तस्मात् ध्वनिः काव्यात्मा इति सः उक्तवान् खलु। तत् अत्र वाच्यात्मत्वं काव्यस्य आत्मा ध्वनिः इति स्ववाक्य विरोधादेव अपास्तम्।
स्ववाक्य विरोधादेव अपास्तम। पूर्वम एवं उक्तवान्, परम एवं उक्तवान्। स्वयमेव किमिति न जानाति इति स्ववाक्येनैव स्वसिद्धान्तः खण्डितः। स्ववाक्यादेव एतत् अपास्तम्। वचनम् इत्यप्यपि स्ववचनविरोधादेव अपास्तम् इत्यपि पाठान्तरं भवतां ग्रन्थे किमस्ति? वचनं तथापि तथैव सम्मस्ति। ध्वनिः काव्यात्मा इति एवं निर्णीतवान्। ध्वनिः कः इति चेत् न वाच्यः न व्यङ्ग्यः न लक्ष्यः इति उक्तवान्। पुनः प्रकारे वक्तव्ये व्यङ्ग्यस्य कश्चन प्रकारः वाच्यः इति कथ्यते। एतन्न भवति। यदि ध्वनिकारस्य गोष्ठ्याम् अहं स्याम् तर्हि अत्रैव ध्वनिकारम् अहम् अवश्यम् अखण्डयिष्यामि। आनन्दवर्धनाचार्येण यदुक्तमेतत् तद् बहु सम्यक् उक्तम्। तस्य मूर्धनि किड्नी आसीत् वा? अरे दर्पणकारेव तद् गृहीतुं न पारितः। निरुक्तशास्त्रे किञ्चित् वाक्यमुक्तवान् यास्कः, नायं स्थाणोरपराधः यदेनम् अन्धो न पश्यति। स्थाणुम् अन्धः न वीक्षते, अन्धः दर्शनसामर्थ्यं नास्ति। स्थाणुं स्तम्भं न दृष्टवान्, तदा सः उक्तवान् स्तम्भो नास्ति। अरे त्वया न दृष्टमिति कारणात् नास्ति इति अर्थो वा? तव दर्शनसामर्थ्यं नास्ति। आनन्दवर्धनाचार्यैः बहु स्पष्टमुक्तमस्ति एतत्। वाच्यः ध्वनेः प्रकारः भवत्येव। बहु स्पष्टमुक्तवान् अस्ति। ध्वन्यालोकाध्ययनकाले भवन्तः अपि ज्ञास्यन्ति। आनन्दवर्धनाचार्यैः बहु स्पष्टमुक्तमस्ति। वाच्यः व्यङ्ग्यस्य प्रकारः भवत्येव। न भवत् मा भवतु मास्तु इति स्थगयितुं कोऽपि न पारयति, ब्रह्मा न पारयति। ते स्वभावः। स्वभावादेव ब्रह्मापि उत्पन्नः। भूतग्रामः अयं अवशः अस्ति प्रकृतेर्वशात्। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्। ब्रह्मापि प्रकृत्यधीनः। ते स्वभावः अस्ति। ध्वनेः प्रकारः वाच्यः भवत्येव। आनन्दवर्धनाचार्य सम्यक् उक्तम्। एषः तत् न दृष्टवान्, तस्मात् खण्डयति। एवं जातं। तदा सभायां स्थिताः सर्वे दर्पणकारपक्षीयाः एव बहवः, सर्वे करताडनं कृतम्। तदा अन्ये पृष्टवन्तः, भवान् इदानीं सर्वेषां लक्षणानि खण्डितः, भवान् प्रायः खण्डनप्रियः इव भाति। इदानीं तव रेस्पान्सिबिलिटी अस्ति, जिम्मेदारी अस्ति। किं लक्षणं काव्यस्य? तर्हि तव लक्षणं वदतु। दोषारोपकाः बहवः लोके तत् सम्यक् नास्ति, सः सम्यक् न कृतवान्, एषः सम्यक् न भाषते, अस्य मुखं सम्यक् नास्ति, अस्य हस्तः सम्यक् नास्ति, नासा सम्यक् नास्ति। एवं बहु प्रकाराः उच्यन्ते। दोषाः सन्ति, दोषारोपणमित्थं कुर्वन्ति। तर्हि भवान् कीदृशः इति प्रष्टव्यं भवति। दोषारोपकाः तथा वर्तन्ते। तव दोषं भवान् पश्यति, तस्य चक्षुः सम्यक् नास्ति इत्युक्तम्। अस्य चक्षुः द्वे चक्षुषी स्तः खलु। एकं चक्षुः कन्याकुमारीं पश्यति, अन्यत् चक्षुः कश्मीरं पश्यति।
सः अन्यस्य चक्षुः सम्यक् नास्ति। एकं चक्षुः कन्याकुमारीं पश्यति, अन्यत् चक्षुः कश्मीरं पश्यति। दर्पणकारैरुक्तं न अस्माभिः लक्षणमुच्यते, वृथाखण्डनं न, एतदेव स्टैण्डर्ड् इति प्रदर्श्यते अस्माभिः।